ॐ अबभाप्मानं वरणेर्भरन्तो तद्यमो राजा भगवान् विशिष्टां लोकस्य राजार्महतो बहान्हिः सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेदि राजा यस्मिन्नेनमभ्यषिञ्छन्त देवाः तदस्य चित्रगुं हविषा यजामा अपपात्मानं भरणेर्भरन्तु ॐ अबभाप्मानं वरणेर्भरन्तो तद्यमो राजा भगवान् विशिष्टां लोकस्य राजार्महतो बहान्हिः सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेदि राजा यस्मिन्नेनमभ्यषिञ्छन्त देवाः तदस्य चित्रगुं हविषा यजामा अपपात्मानं भरणेर्भरन्तु ॐ अबभाप्मानं वरणेर्भरन्तो तद्यमो राजा भगवान् विशिष्टां लोकस्य राजार्महतो बहान्हिः सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेदि राजा यस्मिन्नेनमभ्यषिञ्छन्त देवाः तदस्य चित्रगुं हविषा यजामा अपपात्मानं भरणेर्भरन्तु यमाय स्वाहा भवरणीभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा मम अभवरणी नक्षत्रजन्मवशात् सम्भावित समस्तदोषान्नाशय नाशय सकलशत्रूनुच्चाडयोच्चाडय दीर्घायुष्मन्दं कुरु कुरु विपरीतं यदुत्थितं भयं तत्सर्वं क्षमे क्षमय स्वाहा अभवरणी नक्षत्रदेवतायै धर्मराजाय नमः।